नमस्ते प्रिय प्रेक्षकः सम्प्रति वार्ताः श्रूयन्तां प्रवाचकः डॉक्टर मारार्जी सुप्रशस्त तमिळ् चलचित्र निर्देशकः श्री भारतीराजा महोदयः दिवङ्गतः वार्धक्यसहजैः आमयैः बाधितस्य अस्य अन्त्यं स्वगृह एवे आसीत् 84 वयस्कः सः तमिळ् चलचित्र निर्देशकेषु प्रथमगणनीयः आसीत् 30 वर्षपूर्वं 14 വയതിനിലെ ചലച്ചിത്രദ്വാര സഹ നിദേശകരൂപേണ തമിഴ് ചലച്ചിത്ര മേഖലായാം ആഗതः ആസീത് 20-द्विसहस्रमे वर्षे अस्य अन्तिमं चलचित्रं मीण्डुं मर्यादे आसीत् 4-द्विसहस्रमे वर्षे भारतराष्ट्रं पद्मश्री पुरस्कारं दत्त्वा महाशयमिमं समादरत् बहु चलचित्राणां निर्देशकः सः मोहनलाल महोदयेन साकं तुडरुम् इति मलयाळचलचित्रे अभिनीतवान् च आदराञ्जलयः उन्मादकवस्तुविक्रेतॄन् बन्धितुम् ओपरेशन् तूफान् इति केरळसर्वकारपद्धत्याः भागभाग् भवितुं केरळराज्यगृहमन्त्री श्री रमेश चेन्नित्तला महोदयः जून् मासस्य 15 दिने एर्णाकुलं मण्डले पेरुम्बावूर् देशम् आगमिष्यति। पेरुम्बावूर् राज्ये इतर कर्मकराः उन्मादकवस्तूनां क्रयविक्रये सक्रियरूपेण एव वर्तन्ते इत्यतः गृहमन्त्री देशमिमम् आगच्छति। अतीतदिनेषु कञ्जाब् मारकरासवस्तु प्रभृति उन्मादकवस्तुभिः साकं 20 इतर कर्मकराः निगृहीताः आसन्। आहत्य केरळराज्ये 500-1,000 उन्मादकवस्तुविक्रेतॄन् रक्षपुरुषसङ्घाः निगृहीताः सन्ति। धन्यवादः।